ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। ॐ नमः सोमाय च रुद्राय च नमः। नमस्ताम्राय च चारुणाय च नमः। नमः शङ्खाय च पशुपतये च पशुपतय इति पशुपतये च नमः। नम उग्राय च भीमाय च नमः। नमो अग्रेवताय च अग्रेवतायेत्यग्रे वताय च दूरेवताय च दूरेवतायेति दूरे वताय च नमः। नमो हन्त्रे च हनीयसे च नमः। नमो वृक्षेभ्यो हरिकेशेभ्यो नमः। हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय नमः। नमः शम्भवे च शम्भव इति शम्भवे च मयो भवे च मयो भव इति मयः भवे च नमः। नमः शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय च मयस्करायेति मयः कराय च नमः। नमः शिवाय च शिवतराय च शिवतरायेति शिवतराय च नमः। नमस्तीर्थ्याय च कूल्याय च नमः। नमः पार्याय च चावार्याय च नमः। नमः प्रतरणाय च प्रतरणायेति प्रतरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युत्तरणाय च नमः। नम आधार्याय च आधार्यायेत्याधार्याय चालाध्याय च आलाध्यायेत्यालाध्याय च नमः। नमः षष्ठ्याय च फेन्याय च नमः। नमः सिखत्याय च प्रभाख्याय च प्रभाख्यायेति प्रभाख्याय चेति च। ॐ नमः शिवाय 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 ॐ नमः शिवाय। हर नमः पार्वती पतये।